श्रीवसिष्ठविरचित दारिद्रदहन शिवस्तोत्र विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखर दारणाय कर्पूरकान्तिधवलाय जटादराय दारिद्रदुःखदहनाय नमः शिवाय गौरीप्रियाय कालांतकाय कालान्तकाय गंगादराय गङ्गाधराय गजराजविमर्दनाय दारिद्रदुःखदहनाय नमः शिवाय भक्तप्रियाय भवरोगभयापहाय उग्राय दुःख भवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्रदुःख कदहनाय नमः शिवाय चार्माम्बराय शवभस्मविलेपनाय फालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय धारिद्रदुःख कदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हे माकुशाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तपोपय

कदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्याय पुण्यभरिताय सुरार्चिताय दारिद्रदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीताप्रयाय वृषभेश्वरवाहनाय माताङ्गचर्मवसनाय महेश्वराय दारिद्रदुःखदहनायनमः शिवाया वसिष्ठेन कृतम् स्तोत्रम् सर्वरोगनिवारणम् सर्वसम्पत्करम् शीघ्रम् पुत्रपौत्रादिवर्दनम् त्रिसन्ध्यम् यत्पठे नित्यं न हि स्वर्गममाप्नुयात् इति श्रीवशिष्ठविरचितं दारिद्रदहनशिवस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु